ॐ तामग्निवर्णां तपसा ज्वलन्तीं वैरोचिनीं कर्मफलेषु इष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुदरसिदरसे नमः। कात्यायनाय विद्महे कन्याकुमारीधीमहि तन्नो दुर्गी प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यातिहरे देवी नारायणे नमोऽस्तुते। सर्वस्य रूपी सर्वेशी सर्वशक्तिसमन्विते वायेभ्रास्त्राहिनो देहि दुर्गादेवी नमोऽस्तुते। रोगान् शेषान् दुष्टादुष्टादुलामां सकलानभीष्टान् त्वामाश्रितानाम् अभिरन्नराणां त्वामाश्रानां हैदाप्रयन्ति। सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्या अस्मद्वैरिविनाशनम्। जगदम्ब विश्वपालिनी माता की जय।